ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 43 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ वयं तत्र विभाषा जसि इति सूत्रस्थं विचारं कृतवन्तः। तत्र द्वन्द्वस्य अथवा सर्वनामयुक्तस्य द्वन्द्वस्य जसि परतः विकल्पेन सर्वनामसंज्ञा भवति इत्यस्य अर्थः अस्माभिः विगतपाठे दृष्टः आसीत्। ततश्च तत्र वर्णाश्रमेतरे वर्णाश्रमेतराः इति रूपद्वयं भवति। तदनन्तरं तत्र विशिष्टः कश्चन सिद्धान्तः ज्ञातः। नाम द्वन्द्वात् जसि परतः यदा जसः स्थाने यदा शी इति आदेशः कर्तव्यः भवति, तादृशे आदेशे कर्तव्ये एव सर्वनामसंज्ञायाः विकल्पः। तस्मात् अन्यानि यानि कानिचन अपि कार्याणि तत्र सर्वनामसंज्ञाम् आश्रित्य प्रवर्तन्ते, तेषु कार्येषु कर्तव्येषु सर्वनामसंज्ञा न भवति। तस्य फलं किं? तस्य फलम् इदं यत् तत्र अकच् इति यत् कार्यम् इति यः प्रत्ययः यः टेः पूर्वं भवति, सः वर्णाश्रमेतर इति शब्दे जसि परतः न भवति। अतः वर्णाश्रमेतरक इति तत्र यदि अकच् यदि स्यात् तर्हि ततः जसि परे विकल्पेन रूपद्वयं स्यात्। वर्णाश्रमेतरके वर्णाश्रमेतरकाः इति। परन्तु सिद्धान्तः एषः क्रियते, नाम ई इति, नाम जसः स्थाने यदा ई कर्तव्यः तादृश आदेशे कर्तव्ये एव तत्र सर्वनामसंज्ञायाः विकल्पः, अन्यथा निषेधः। अत एव तत्र अकच् इति न भवति, परन्तु कप् प्रत्ययः एव भवति। सति तु कप् प्रत्यये वर्णाश्रमेतर इत्यस्मात् शब्दात् अनन्तरं जस् प्रत्ययः एव न लभ्यते, मध्ये क प्रत्ययस्य व्यवधानात्। यद्यपि कप् प्रत्ययानन्तरं वर्णाश्रमेतरक इति एव शब्दः सिद्धः भवति, परन्तु वर्णाश्रमेतर इति द्वन्द्वः यः वर्तते, यतः द्वन्द्वकरणानन्तरं कप् प्रत्ययः तत्र आगतः, तस्मात् द्वन्द्वात् परतः जस् न लभ्यते, अपि तु मध्ये कप् प्रत्ययः तत्र व्यवधायकः भवति इति कृत्वा साक्षात् जसः परकत्वाभावात् तत्र सर्वनामसंज्ञायाः द्वन्द्वे च इति निषेधः एव तत्र प्रवृत्तः भवति। अतः वर्णाश्रमेतरकाः इत्येव रूपं भवति। अपि च भाष्ये काचित् विशिष्टा युक्तिः अस्माभिः दृष्टा, अर्थात् भाष्ये प्रामाण्यं पुरस्कृत्य व्याख्यात्रा तत्र या चर्चा कृता, नाम यदि वयम् इतरशब्दस्य पृथक्तया आदौ एव अकच प्रत्ययं कुर्मः, तदनन्तरम् अकचसहितस्य तस्य द्वन्द्वे समावेशं कुर्मः, वर्णाश्च आश्रमाश्च इतरके च, तदा तु तत्र विभाषा जसि इति विकल्पः प्रवर्तते। तदा तु रूपद्वयं भविष्यत्येव, वर्णाश्रमेतरके वर्णाश्रमेतरकाः इति। परन्तु आदौ द्वन्द्वं कृत्वा ततः परम् अकच् अत्र न प्रवर्तते इति केचन विचाराः अस्माभिः उदग्रन्थस्थाः अपि अत्र स्पृष्टाः। यद्यपि उदग्रन्थस्थविचारेषु कदाचित् जाटिल्यं तत्र अस्माभिः अनुभूयेत, परन्तु मूलस्य अवगमाय तु अस्माभिः तत्र यत्नः कर्तव्यः एव इति तत्र
एतावान् विषयः अस्माभिः विभाषाजसि इति सूत्रविषये पठितः। ततः च तत्र अग्रिमं सूत्रम् अस्माभिः पठितं प्रथमचरमतया अल्पार्थकतिपयनेमाश्च इति। तत्र सूत्रे यानि पदानि वर्तन्ते प्रथमचरम तय तयति प्रत्ययः अल्प अर्ध कतिपय नेम एतेषां विकल्पेन सर्वनामसंज्ञा भवति यदा जसः किमपि कार्यं कर्तव्यं भवति। तदेव उक्तम् एते जसः कार्यं प्रति उक्तसंज्ञाः वा स्युः। नाम तदेव जसः स्थाने सर्वनामसंज्ञामाश्रित्य किं कार्यं भवति, शी इति आदेशः खलु, तादृशे कार्ये कर्तव्ये एतेषां विकल्पेन सर्वनामसंज्ञा भवति इति तस्य अर्थः अस्माभिः दृष्टः। अपि च तत्र प्रथमे प्रथमाः, चरमे चरमाः इत्यादीनि रूपाणि दृष्टानि। तयप् तत्र प्रत्ययः वर्तते, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति परिभाषया द्वितये द्वितयाः इत्यादीनि रूपाणि अस्माभिः साधितानि। नेमे नेमाः, तत्र उभयत्र विभाषा एषा भवति इत्यपि अस्माभिः दृष्टं। तत्र नेम इति शब्दः यः वर्तते सः गणे एव पठितः नाम सर्वादिगणे पठितः। तस्य नित्यतया सर्वनामसंज्ञा प्राप्यमाणा आसीत् सर्वादीनि सर्वनामानि इत्यनेन, परन्तु जस् प्रत्यये परतः केवलः तत्र विकल्पः आरब्धः। ततश्च तत्र नाम अन्ये तु शब्दाः प्रथमादयः कतिपयान्ताः सूत्रे ये पठिताः ते तु गणे न पठिताः इति कृत्वा तेषां सर्वनामसंज्ञा न प्राप्ता आसीत्। तेषामपि जसि परतः विकल्पार्थम् इदं सूत्रम् आरब्धम्। अतः तत्र प्राप्तविभाषा एषा अथवा उभयत्र विभाषा एषा इति अस्माभिः तत्र दृष्टम्। नेमशब्दस्य रूपाणि सर्वशब्दवत् भवन्ति इति च दृष्टम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत् शेषं सर्ववदिति नेमशब्दस्य सर्वादिगणे पाठाभावादिति भावः। एवं रीत्या एषापि तत्र पङ्क्तिः काचित् अस्माभिः पठिता। अयम् आसीत् 43 पाठः तत्र अजन्तपुल्लिङ्गप्रकरणस्य। इदानीम् अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 44 पाठः भवति आरब्धः। तत्र अग्रे वार्तिकम् एकं पठ्यमानं वर्तते। तत्र व्याख्याता इङ्गितं कुर्वन्नस्ति। विभाषाप्रकरण इति तत्र पश्यन्तु। विभाषाप्रकरणे तीयस्य ङित्सूपसङ्ख्यानम् इत्युक्तम्। नाम विभाषाप्रकरणे अस्मिन् नाम विकल्पस्य प्रकरणे अस्मिन्, विकल्पप्रकरणं खलु प्रचलति विभाषाजसि इत्यतः आरभ्य 32 सूत्रं विभाषाजसि, तदनन्तरं प्रथमचरमतया अल्पार्थकतिपयनेमाश्च इति तत्र वार्तिकं पठ्यते। आदौ वार्तिकस्य पदपरिचयं प्राप्नुमः। विभाषाप्रकरणे इति तत्र सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। विभाषायाः प्रकरणं विभाषाप्रकरणम् एवं रीत्या तत्र षष्ठी तत्पुरुषसमासो भवति। तीयस्य इति षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तं वर्तते। ङित्सु इति सप्तमी विभक्तेः एकवचनं रूपं भवति। ङ इति यस्य ङ इति येषां ते ङितः तेषु ङित्सु। उपसङ्ख्यानमिति प्रथमान्तं भवति। ततः
वार्तिकस्य अर्थः कर्तव्यः। व्याख्याता कथयन्नस्ति, पश्यन्तु। विभाषा जसि इत्यधिकारे तीयान्तस्य, नाम तीय इति प्रत्ययः कश्चन, द्वेस्तीयः इत्यादिभिः सूत्रैः अग्रे तद्धितप्रकरणे अस्माभिः तीयप्रत्ययः द्वितीय तृतीय इत्यादिरूपाणां साधनाय पठिष्यते। समीचीनं। तदत्र उच्यमानं वर्तते तीयस्य अर्थात् तीयान्तस्य। तीय इति प्रत्ययः, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, अतः एतादृशः अर्थः आगच्छति तीयान्तस्य। सम्यक्। अग्रे कथयति ङे ङसि ङस् ङि। ङितः कति वर्तन्ते? सर्वेष्वपि एकविंशत्यां सुप्सु चत्वारः ङितः वर्तन्ते खलु। ङे ङसि, ङे अर्थात् चतुर्थी एकवचनं, ङसि अर्थात् पञ्चमी एकवचनं, ङस् अर्थात् षष्ठी एकवचनं, ङि अर्थात् सप्तमी एकवचनं। समीचीनं। ङे ङसि ङस् ङि इत्येतेषु ङित्सु परेषु, ङित्सु तत्र निमित्तसप्तमी अस्ति, अतः तत्र निमित्तसप्तम्याश्रयणेन प्रकृते तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषाबलात् ङित्सु परेषु, नाम ङित्सु यदा यः कोऽपि ङित् प्रत्ययः परतः भवति तदा। सम्यक्। सर्वनामसंज्ञावचनं कर्तव्यम् इत्यर्थः, नाम सर्वनामसंज्ञावचनं ङित्सु परतः तीयान्तस्य कर्तव्यः। परन्तु क्व? विभाषाप्रकरणे, अर्थात् विकल्पेन तीयान्तस्य शब्दस्य, अर्थात् तीय इति प्रत्ययान्तस्य शब्दस्य सर्वनामसंज्ञा वक्तव्या। कदा? यदा तस्मात् तीयान्तात् परतः चतुर्थीविभक्तेः एकवचनस्थः प्रत्ययः ङे इति ङित्, अथवा ङसि इति ङित् पञ्चमी विभक्तेः एकवचने, अथवा ङस् इति ङित् षष्ठी विभक्तेः एकवचने, अथवा ङि इति ङित् सप्तमी विभक्तेः एकवचने यदा भवति तदा तत्र सर्वनामसंज्ञायाः तीयान्तस्य विकल्पः वक्तव्यः। तर्हि किं भविष्यति सर्वनामसंज्ञायाः विकल्पेन? सर्वनामसंज्ञायाः विकल्पेन सर्वनामसंज्ञाम् आश्रित्य प्रवर्तन्ते यानि कार्याणि, तानि कार्याणि अपि विकल्पेन तत्र भविष्यन्ति वा न वा? अतः एतावत् वार्तिकस्य अर्थं कथयित्वा ततः परं साक्षात् उदाहरणं प्रस्तौति। मूले पश्यन्तु, द्वितीयस्मै, द्वितीयाय कथयति द्वयोः पूरणः द्वितीयः, तस्य पूरणे डट् इत्यतः पूरणः इत्यस्य अनुवर्तनं भवति तत्र तद्धिताधिकारे। पूर्णार्थकसङ्ख्या एषा वर्तते। यथा चतुर्थः, पञ्चमः, षष्ठः, सप्तमः, नवमः, अष्टमः, एवं खलु 20तमः, 90तमः, तद्वत् पूर्णार्थकप्रत्ययः एषः अत्र प्रयुज्यते तीय इति। अतः तत्र द्वयोः पूरणः द्वितीयः इत्युच्यते। तर्हि तत्र द्वि इति शब्दात् तीय इति प्रत्ययः पूर्णार्थकः भवति। सम्यक्। द्वितीय सुप्रत्ययः सस्य ऋत्वविसर्गे सति द्वितीयः इति रूपं तत्र सिद्धं भवति। तत्र व्याख्याता अग्रे सूत्रमपि अस्ति कथयन्। किं कथयति तत् पश्यन्तु। द्वेस्तीयः इति पूर्णे तीयप्रत्ययः, अर्थात् तस्य पूर्णे डट् इत्यतः पूर्णार्थः अत्र अनुवर्तते, तस्य च अर्थस्य विषये अस्माभिः विस्तरेण तद्धितेषु पठिष्यते इत्युक्तमेव। अतः तस्मिन् अर्थे प्रकृते डट् इति प्रत्ययः नैव, डटः अपवादः तीय इति प्रत्ययः द्वि इति शब्दात् भवति। अतः द्वितीय इति रूपं सिद्धं भवति। द्वेस्तीय इति सूत्रमेव वर्तते।
तत् सूत्रमपि वयं तस्य पूर्णे डट् इति सूत्रानन्तरं तत्र तद्धितेषु पठिष्यामः, यतः तीय इति प्रत्ययः तद्धितप्रत्ययः भवति। तद्धिताश्च प्रातिपदिकेभ्यः विधीयन्ते। अतः एव अत्र नाम तीय इति प्रत्ययः अपि अस्माभिः दृष्टं यत् वयं तस्य विधानम् अपि तत्र द्वि इति शब्दात् प्रातिपदिकात् कृतवन्तः इति। समीचीनम्। अग्रे कथयति इत्यादि इति। तर्हि पश्यन्तु, रूपे कः विशेषः नाम विकल्पेन उदाहरणद्वयं यदस्माकं पुरतः वर्तते तत्र कः विशेषः तत् पश्यन्तु। तत्र उक्तं द्वितीयस्मै, द्वितीयाय इत्यादि। तत्र द्वितीय इति शब्दात् ङे इति प्रत्ययः भवति। तर्हि द्वितीय इति शब्दस्य विकल्पेन सर्वनामसंज्ञा खलु उक्ता। विकल्पेन सर्वनामसंज्ञायां तर्हि ङे स्थाने सर्वनाम्नः स्मै इत्यनेन सर्वनामसंज्ञाम् अथवा सर्वनामसंज्ञकं शब्दम् आश्रित्य स्मै इति आदेशः यः भवति, एवं खलु, सः आदेशः एकस्मिन्नेव पक्षे भवति, अपरस्मिन् पक्षे तु न भवति। अतः द्वितीयस्मै इत्येव भवति, अपरत्र द्वितीयाय इति च भवति। यत्र सर्वनामसंज्ञा न भवति तीयान्तस्य अस्य यस्मिन् पक्षे, तत्र तु ङेर्यः इत्यनेन यादेशे सति रामाय इतिवत् द्वितीयाय इत्येव रूपं तत्र भवति। सम्यक्। अग्रे कथयति, मूले उक्तं खलु इत्यादि, अतः तद्विषये कथयति इत्यादि इति। तत्र कथयति व्याख्याता, नाम इत्यादि इत्यनेन अन्येषु ङित्सु परेषु अपि, अन्येषु ङित्सु प्रत्ययेषु परेषु अपि अत्र रूपाणि बोध्यानि इत्यर्थः। तर्हि तत्र पञ्चम्यां ङसि इति प्रत्ययः भवति। यथा सर्वस्मात् इति साधितं तद्वद् द्वितीयस्मात्, यथा रामात् इति साधितं तथा पक्षे नाम यत्र तीयान्तस्य सर्वनामसंज्ञा न भवति तत्र द्वितीयात् इत्यपि रूपं भवति। द्वितीयशब्दात् ङसि, ङसि इत्यस्य स्थाने ङसिञो स्मात्स्मिनो इत्यनेन स्मादादेशे सति द्वितीयस्मात् इति रूपं भवति। सर्वनामसंज्ञा यस्मिन् पक्षे नास्ति तत्र तु आदादेशः एव भविष्यति, ताङ्घिङसामिनात् स्याः इत्यनेन। अतः तत्र द्वितीयात् इत्येव रूपं भवति। समीचीनं। ततः सप्तमी विभक्तेः एकवचने अपि तत्र ङि इति प्रत्ययः ङित् अस्ति। तर्हि तत्र सर्वशब्दात् सर्वनाम ङि प्रत्यये परतः किं कार्यं पठितं, स्मिन्नादेशः कस्य स्थाने, ङेः स्थाने। तद्वद् अत्रापि भविष्यति एकस्मिन् पक्षे, यतः तीयान्तस्य द्वितीय इत्यस्य विकल्पेन सर्वनामसंज्ञा, अतः द्वितीयस्मिन् सर्वनामसंज्ञा पक्षे, यस्मिन् पक्षे सर्वनामसंज्ञा न भवति तत्र तु द्वितीये इत्येव रूपं भवति। समीचीनं। द्वितीयस्मिन्, द्वितीये इत्यादि शब्दार्थः नाम एवं रीत्या एतद् अस्य आदिशब्दस्य अत्र भावः अस्ति मूले कथनस्य, नाम अन्यानि अपि रूपाणि अत्र ज्ञातव्यानि। मूले अन्यदपि उक्तम्, उपरि पश्यन्तु। एवं तृतीयः, एवं खलु, तीयप्रत्ययान्ताः केवलः द्वितीय इत्येव शब्दः न भवति, परन्तु तृतीय इत्यपि कश्चन शब्दः तत्र भवति। कथयति एवं तृतीयः, अर्थात् अग्रे कथयति ङित्सूदाहर्यः इति शेषः, नाम ङित्सु परेषु उदाहर्तव्यः, तस्य उदाहरणं प्रदेयम् अथवा उदाहरणम् अस्माभिः ज्ञातव्यं ङित्सु परेषु इति भावः। समीचीनं। ततः अग्रे कथयति तृतीय इति शब्दस्य रूपसिद्धिं कथयति, नाम कथं तृतीयशब्दः सिद्ध्यति, कथं तस्य तीयप्रत्ययान्तता भवति।
कथयति त्रेः सम्प्रसारणं च इति पूर्णे तीयप्रत्ययः रेफस्य सम्प्रसारणं ऋकारः सम्प्रसारणाच्च इति पूर्वरूपं समग्रामपि सिद्धिं रूपसिद्धिं तृतीयशब्दस्य उक्तवान्। यतः तत्र कश्चन विशेषः अस्ति। आदौ त्रि इति इकारान्तः नित्यबहुवचनान्तः शब्दः अस्माभिः अत्र स्वीकर्तव्यः। तस्मात् एतत् सूत्रं व्याख्यात्रा उक्तं खलु, यच्च अस्माभिः तद्धितेषु पठिष्यते। किं त्रेः सम्प्रसारणञ्च एतेन सूत्रेण कार्यद्वयं क्रियते। एकं तु तीयप्रत्ययः। का स्थितिः जाता? त्रि अर्थात् ह्रस्व इकारः अस्ति अन्ते, त्रि तीय, सम्यक्। परन्तु तृतीय इति रूपस्तु नापेक्षितः। तृतीय ऋवर्णः तत्र अपेक्षितः। रेफोत्रवर्ती इकारः त्रि इति नापेक्षितः। अतः तत्र किं कार्यं कर्तव्यं? कथयति इति पूर्णे तीयप्रत्ययः। ततः कथयति रेफस्य सम्प्रसारणं ऋकारः। त्रि इति इकारान्ते शब्दे यः रेफः अस्ति खलु, तस्य स्थाने सम्प्रसारणवर्णः ऋकारः अपि भवति इति। अतः का स्थितिः जायते? त रि क्षन्तव्यः त ऋ इ तीय। तदनन्तरम् अग्रे किं कार्यं कर्तव्यं? सम्प्रसारणाच्च इति पूर्वरूपं। सम्प्रसारणाच्च इत्यनेन सूत्रेण पूर्वरूपं भवति। नाम इकारः ऋकारे एव आगत्य विलीनः भवति। अतः नाम उभयोः पूर्वपरयोः स्थाने पूर्वरूपम् एकादेशः भवति इत्यर्थः। अतः का स्थितिः जायते? त ऋ तृ तीय तृतीय, एवं रीत्या तृतीय इति शब्दः अत्र सिद्धः भवति। समीचीनम्। अत्र पश्यन्तु, अन्ते तीयप्रत्ययः अस्ति। अतः तीयान्तस्य अस्य सर्वत्रापि ङित्सु परेषु विकल्पेन सर्वनामसंज्ञा भवति। विकल्पेन सर्वनामसंज्ञायाम् अत्र यथा द्वितीयशब्दस्य रूपद्वयं दृष्टं तद्वत् अत्रापि भविष्यति। चतुर्थी एकवचने तृतीयस्मै तृतीयाय उभयतः अपि साधु। पञ्चमी विभक्तेः एकवचने तृतीयस्मात् तृतीयात् इति रूपद्वयं भविष्यति। सप्तमी विभक्तेः एकवचने तृतीयस्मिन् तृतीये सर्ववत् रामवत् च। आम्, षष्ठी विभक्तेः एकवचने तत्र सर्वनामकार्यं किमपि नास्ति। अतः तत्र व्यत्यासो नास्ति। पर्जन्यवल्लक्षणप्रवृत्त्या तत्र विकल्पेन सर्वनामसंज्ञा प्राप्ता चेदपि तत्र व्यत्यासो नास्ति। नाम सर्वनामसंज्ञा कार्यं तत्र किमपि नास्ति। अतः सर्वनामसंज्ञा तत्र क्रियते न क्रियते चेदपि विषयः समान एव अस्ति। अतः तत्र तृतीयस्य इत्येव रूपं भवति, द्वितीयस्य इत्येव च रूपं भवति। यथा सर्वस्य इति भवति। भेदः दृश्यते चतुर्थी एकवचने, पञ्चमी एकवचने, सप्तमी एकवचने च इति भावः। समीचीनम्। एतावान् विषयः उदाहरणसम्बद्धः। इदानीम् अत्र कश्चन विशिष्टः विचारः उच्यमानः वर्तते। एतत् सम्बद्धः एव, एतत् वार्तिकसम्बद्धः एव, परन्तु विशिष्टः विचारः अस्ति, मूले अस्ति। अतः सः अस्माभिः ज्ञातव्यः। तदर्थम् अग्रिमविचारार्थम् अवतरणिकाम् उपस्थापयन् कथयति व्याख्याता। किं पश्यन्तु, ननु प्रकारवचने जातीयर् इति पटुशब्दात् जातीयरि पटुजातीयशब्दः एवं खलु। पटुशब्दात् जातीयप्रत्ययः क्रियते। एकं सूत्रम् अग्रे पठिष्यते, प्रकारवचने जातीयर् अग्रे पठिष्यते, तद्धितेषु तदस्माभिः पठिष्यते। समीचीनम्।
इति पटुशब्दः नाम पटु इत्यस्मात् शब्दात् जातीयर् इति प्रत्ययः, जातीयर् इत्यस्य जातीय इति अवशिष्यते। समीचीनम्। कथयति पटुजातीयशब्दः नाम पटुजातीयशब्दः तत्र सिद्धो भवति इति। सम्यक्। तस्यापि तीयान्तत्वात् खलु, नाम पटुजातीय इति शब्दस्यापि तीयान्तत्वात् नाम तस्यापि तीयप्रत्ययान्तत्वात्, तस्य अन्ते तीय श्रूयते, यद्यपि तीय इति प्रत्ययः नास्ति तत्र, प्रत्ययस्तु तत्र जातीयर् इति अस्ति, जातीयर् इत्यस्यापि जातीय इति वर्तते। अपि च सः कस्मिन् अर्थे विहितः? प्रकारवचनार्थे। प्रकारवचनं नाम किं? तत्सर्वं तद्धितेषु पठिष्यते। नाम पटुप्रकारकः इत्यर्थः अथवा पटुजातीयः इत्यर्थः। तत्र प्रकारस्य विशिष्टः अर्थः अथवा तत्र विशिष्टः अर्थः तु अग्रे ज्ञास्यते, परन्तु सद्यः पटुप्रकारकः एषः यः वर्तते सः पटुजातीयः भवति इति सद्यः अत्र भवन्तः चिन्तयन्तु। सद्यः अर्थेन तावत् प्रयोजनं नास्ति, अर्थेन किञ्चित् प्रयोजनमस्ति, परन्तु मुख्यं प्रयोजनं तु अत्र भिन्नमेव वर्तते अस्माकम्। अस्तु, कथयति पटुजातीशब्दः सिद्ध्यति। सम्यक्, तत्र कथयति अग्रे, तस्यापि तीयान्तत्वात्, नाम तीयप्रत्ययः तत्र नास्ति, प्रत्ययस्तु जातीय अस्ति, तथापि तीय तत्र अन्ते श्रूयमाणं वर्तते। सम्यक्। कथयति नित्सु सर्वनामत्वविकल्पः स्यात्। एवं खलु। तथा चेत् पटुजातीय इति शब्दस्यापि चतुर्थीविभक्तेः एकवचने पटुजातीयस्मै इति रूपं स्यात्। तत्तु अनिष्टं। पञ्चम्यां पटुजातीयस्मात्, सप्तम्यां पटुजातीयस्मिन् इति इमानि अपि रूपाणि, इति एते रूपे अपि स्याताम्। ये तु अनिष्टे नापेक्ष्येते वा न वा? तर्हि तत्र उच्यते, नाम अत्र भोः अत्र तीय इति अन्ते श्रूयते, अतः अन्ते श्रवणकारणेन अस्य पटुजातीयशब्दस्यापि तत्र सर्वनामसंज्ञाविकल्पः भवति इति न शङ्कनीयं। कुतः? उपायः उच्यते। अर्थवदिति मूले पश्यन्तु, अर्थवदग्रहणान्नेह परिभाषा अस्माभिः पठिता वर्तते। प्रादुः ढोढ्येषु इत्यत्र सन्धिप्रकरणे विस्तरेण तत्परिभाषायाः अस्माभिः चिन्तनं कृतं वर्तते, वा न वा? एवं किल। तर्हि तत्र वयं पठितवन्तः यत् अर्थवदग्रहणे नानर्थकस्य ग्रहणम्। एवं खलु। राजेः पृथग्भ्राजग्रहणात् ज्ञापकात् इति तत्र पठितमासीत्। तत्रत्यः विचारः बुद्धौ अस्ति चेत् अत्र अवगमने एकं क्षणमपि नापेक्षितम्, एकस्य क्षणस्यापि अपेक्षा अस्माकं नास्ति। अस्तु, तर्हि पश्यन्तु, अर्थवदग्रहणेन अनर्थकस्य इति परिभाषया अर्थवानेव तीयोऽत्र गृह्यते, जातीयरितु समुदायस्य एव अर्थवत्वं न तु तदेकदेशस्येति भावः इति। एवं खलु। तत्र तीयप्रत्ययस्य विषये उक्तम् अस्ति वार्तिके। सः तीयप्रत्ययः यत्र अर्थवान् तत्रैव तस्य वार्तिकस्य प्रवृत्तिः। अर्थवान् क्व? द्वेस्तीयः, त्रयः सम्प्रसारणञ्च इत्यादिषु। यत्र तु सः अनर्थकः तत्र वार्तिकस्य प्रवृत्तिः न। अनर्थकः क्व? जातीयर्, तस्य जातीय इति अवशिष्यते, तत्र तस्य अर्थवत्वं वर्तते, तत्र तस्य अनर्थकत्वं वर्तते। समग्रस्य जातीय नाम रेफस्य इति संज्ञानन्तरं जातीय एतावतः समग्रस्य कश्चन प्रत्ययस्य अर्थः भवति। कः अर्थः? प्रकारवचने जातीयर्, प्रकारवचनार्थः तस्य भवति, प्रकारार्थः तस्य भवति।
जातीय इति प्रत्ययस्य एकदेशः एकदेशः तीय इति अनर्थकः। य इति एकदेशो वा, जा इति एकदेशो वा, जाती इति एकदेशो वा, तीय इति एकदेशो वा, कथञ्चिदपि तस्य कश्चन एकदेशः भिन्नः क्रियते यदि, तर्हि तस्य अनर्थकत्वं भवति। समग्रस्य जातीय इत्यस्य एव प्रत्ययस्य अर्थवत्वम् अस्ति। आम्, द्वेस्तीयः त्रेः सम्प्रसारणम् इत्यत्र तु साक्षात् प्रत्ययः तीय इत्येव अस्ति, तस्य च अर्थः वर्तते, पूर्णार्थे सः विधीयते। आं खलु, एवं खलु। आं, तीय इत्यस्यापि एकदेशः यदि गृह्येत, य अथवा ती इत्येव, तर्हि तस्य तत्र अनर्थकत्वमस्ति एव, परन्तु तीय इति समग्रस्य तु सार्थकत्वं वर्तते। तस्य एव तीय इत्यस्य नाम अर्थवत्वं वर्तते, तस्य एव तीय इत्यस्य जातीय इत्यस्मिन् अनर्थकत्वं वर्तते। समीचीनम् इति अर्थवदग्रहणपरिभाषया सत्यं पटुजातीय इत्यत्रापि अन्ते तीय इति श्रूयमाणं वर्तते, परन्तु अत्र तीय इत्यस्य ग्रहणं न भवति, तस्य अनर्थकत्वात्। यत्र एषः अर्थयुक्तः अर्थवान् वर्तते एषः तीय, तादृशतीयान्तस्य एव तत्र सर्वनामसंज्ञाविकल्पः वक्तव्यः। अनर्थकतीयान्तस्य पटुजातीय इत्यादिकस्य तु सर्वनामसंज्ञाविकल्पः न वक्तुं शक्यः इत्युच्यते। समीचीनम्। ततः तत्र अग्रे अस्मिन् विचारे एतावानेव विशेषः अत्र वर्तते। सम्यक्। इदानीं मित्राणि, सर्वनामसंज्ञाविषये तत्रापि अकारान्तसर्वनामसंज्ञाशब्दानां विषये सद्यः एतावत् उक्त्वा इदानीं शब्दान्तराणां विषये अग्रे चर्चा क्रियमाणा वर्तते। समीचीनं। परन्तु सद्यः इतोपि वयं तत्र अजन्तपुल्लिङ्गप्रकरणे एव स्मः इति न विस्मर्तव्यम्। सम्यक्। तत्रापि सद्यः अस्माभिः अकारान्तपुल्लिङ्गशब्दानां विषये एव पठ्यमानं वर्तते इत्यपि न विस्मर्तव्यं। सम्यक्। यतः प्रकरणे वयं किमादाय पठन्तः स्मः इति आदौ स्पष्टता स्यात्। वयं किं पठन्तः स्मः, सा स्पष्टता आदौ सर्वदापि बुद्धौ स्थापनीया। अन्यथा पाणिनीयशास्त्रे षड्लिङ्गप्रकरणमपि पाणिनीयशास्त्रसमुद्रस्य एकः विशिष्टः भागः भवति। तत्र वयं किं पठन्तः स्मः तावदेव, किं प्रकरणं पठन्तः स्मः, किमन्तान् शब्दान् पठन्तः स्मः, अकारान्तान् वा आकारान्तान् वा, तद्बुद्धौ स्थापयामः। ततः अग्रे अग्रे स्पष्टता भवति। किं पठन्तः स्मः इत्येव यदि तत्र पौर्वापर्यपूर्वकं स्पष्टताम् आदाय वयम् अग्रे यदि न गच्छामः, तदा भ्रमः स्वाभाविकः। तर्हि पश्यन्तु, इतः अग्रे वयम् इतोपि जरायाः जर्सन्यतरस्यां पद्दन्नो मासन्नषसन् इत्यतः आरभ्य अग्रे एकं सूत्रमागमिष्यति। किं विभाषाङ्श्योः इति तावत् सूत्रं यावत् अकारान्तपुल्लिङ्गशब्दानां विषये एव पठन्तः स्मः। अपि च मया पूर्वमेव प्रकरणस्य आरम्भे एव इदं स्पष्टीकरणं भवतां कृते कृतमासीत्। अजन्तपुल्लिङ्गप्रकरणस्य आरम्भे एव किं स्पष्टीकरणं, यत् वयं तत्र अकारान्तपुल्लिङ्गप्रकरण नाम अस्मिन् सर्वस्मिन् अपि षड्लिङ्गप्रकरणे अकारादिक्रमं पुरस्कृत्य एव शब्दानां तदन्तानां शब्दानां विषये क्रमशः पठिष्यामः। एवं खलु भवन्तः स्मरेयुः। तन्नाम प्रत्याहारक्रमः यः वर्तते, वर्णानां प्रत्याहारे यथा क्रमः वर्तते तद्वत्, यथा अ
तदनन्तरं दीर्घः आ, इ, दीर्घः इ, ऊरु लु, तदनन्तरं व्यञ्जनानि हयवर इति एवं क्रमेण एव अस्माभिः सर्वस्मिन्नपि लिङ्गे शब्दाः अथवा शब्दानां व्याख्यानम् अग्रे शब्दानां व्युत्पादनम् अन्वाख्यानं वा अथवा ग्रन्थः एषः पठिष्यते तत्क्रमम् आदायैव। समीचीनम्। अस्तु, तर्हि एतावता अकारान्तसर्वनामशब्दानां विषये उक्त्वा, ततः पूर्वं सामान्येन अकारान्तशब्दानां विषये पूर्वं रामशब्दसिद्धिव्याजेन प्रतिपादितं, तदनन्तरम् इदानीम् अकारान्तसर्वनामशब्दानां विषये प्रतिपादितम्। इदानीं सर्वनामशब्दानां तु अकारान्तेषु तत्रापि पुल्लिङ्गे यावती चर्चा कर्तव्या आसीत् सा चर्चा समाप्ता। लिङ्गान्तरे सर्वनामशब्दानाम् अथवा हलन्तानां च सर्वनामशब्दानाम् अग्रे वक्ष्यते व्यवस्था। इदानीम् अकारान्तपुल्लिङ्गशब्दसम्बद्धा अन्यापि तत्र व्यवस्था काचित् वर्तते अथवा अन्याः व्यवस्थाः काश्चन वर्तन्ते, ताः व्यवस्थाः अधुना उच्यमानाः वर्तन्ते। इतः अग्रे सर्वनामशब्दान् आदाय विचारः नास्ति तत्र अकारान्तपुल्लिङ्गेषु। समीचीनम्। अस्तु, तर्हि तत्र कथयति, व्याख्यातारम् आदौ अनुसरामः, कं विचारम् अग्रे ग्रन्थकारः नयन्नस्ति इति व्याख्याता अस्मान् तत्र प्रवेशयति। कथयति, निष्क्रान्तः जरायाः निर्जरः। एवं खलु, जरायाः यः निष्क्रान्तो भवति सः निर्जरः भवति। कश्चन शब्दः, कः शब्दः? निर्जरशब्दः, तस्य प्रथमा विभक्तेः एकवचने निर्जरः इति भवति। निर्जरा नाम वृद्धावस्था इति वयं जानीमः। निष्क्रान्तः जरायाः निर्जरः। निर्जरः इत्यत्र समासप्रकारम् अपि च शब्दस्य सिद्धिप्रकारं समासवृत्तिमाश्रित्य, नाम अत्र कः समासः अस्ति, कस्य स्थाने कः आदेशः भवति इति अस्माकं ज्ञानार्थं व्याख्याता तत्र अस्ति कथयन्। किं कथयति पश्यन्तु। निरादयः क्रान्ताद्यर्थे इति समासः। निरादयः क्रान्ताद्यर्थे पञ्चम्य इति एकं सूत्रमेव अस्माभिः अग्रे पठिष्यते। समीचीनम्। ततः गोस्त्रियोः इति ह्रस्वत्वं। समीचीनं। गोस्त्रियोरुपसर्जनस्य इत्यनेन तत्र ह्रस्वः उच्यते। नाम अत्र लौकिकविग्रहः कः? निष्क्रान्तः जरायाः इति लौकिकविग्रहः। अलौकिकविग्रहः कथं? जरा ङसि निर्। समीचीनं। समासः अनेन वार्तिकेन निरादयः क्रान्ताद्यर्थे पञ्चम्या, तदनन्तरं सुपोधातु कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा सुपोधातु प्रातिपदिकयोः इत्यनेन सुब्लुक् ङसि इत्यस्य लोपः भवति। सम्यक्। तत्र निर् जरा नाम निर् इत्यस्य उपसर्जनं पूर्वम् इत्यनेन पूर्वनिपातः भवति। निर् जरा। सम्यक्। निर्जरा इत्यवस्थायां तदेव, परन्तु अत्र अन्यः अपि प्रकारः समासस्य उच्यते, तद् अग्रे वक्ष्यते। परन्तु ततः पूर्वं किं कथयन्नस्ति? गोस्त्रियोः इति ह्रस्वत्वं। नाम गोस्त्रियोरुपसर्जनस्य इत्यनेन जरा इति शब्दः अस्ति खलु, तस्य यः आकारः अस्ति तस्य आकारस्य ह्रस्वः भवति। निर्जरा इति आगच्छति। निर्जरा शब्दात् सुप्रत्ययः, प्रथमाविभक्तेः एकवचने सुप्रत्ययः भवति, सस्य ऋत्वे विसर्गे सति निर्जरः इति शब्दः सिद्धः भवति। समीचीनम्। इति एकः प्रकारः। नाम तत्पुरुषसमासाश्रयणेनापि निर्जर इति शब्दः सिद्धः भवति। समीचीनम्। अपरत्र तत्र बहुव्रीहिसमासाश्रयणेनापि तत्र निर्जर इति शब्दः अस्माभिः साधयितुं शक्यः। तस्य
व्युत्पत्तिप्रकारं तु कथयन्नस्ति अग्रे व्याख्याता। पश्यन्तु किं कथयति। निर्गता जरा यस्मात् इति बहुव्रीहिः वा। नाम यस्मात् जरा निर्गता इति बहुव्रीहिः अपि कर्तुं शक्यते। जरा नाम वृद्धावस्था इत्युक्तमेव। सम्यक्। तदापि निर्जरा इति अवशिष्यते। तत्रापि गोस्त्रियोरुपसर्जनस्य इत्यनेन एव जरा इत्यत्र यः आकारः वर्तते तस्य बहुव्रीहिपक्षे अपि अस्माभिः ह्रस्वः वक्तुं शक्यः। समीचीनम्। ततः तत्र अग्रे कथयति अस्य निर्जरशब्दस्य विशेषं दर्शयितुम् आह। नाम अत्र निर्जरशब्दे अस्ति कश्चन विशेषः। अग्रे निर्जर इति शब्दमादाय अस्माभिः तत्र काश्चन परिभाषाः अपि च केचन उदग्रन्थस्थाः सिद्धान्ताः ये च मूले एव ग्रन्थकारेण चर्चिताः वर्तन्ते, कांश्चन च व्याख्याता कथयिष्यति। अत्र बहुविधः विशेषः अस्ति। तं बहुविधं विशेषं वयम् अग्रे पठिष्यामः। सद्यः अस्माभिः निर्जर इति अकारान्तपुल्लिङ्गशब्दस्य सिद्धिः, यद्यपि अन्येषु लिङ्गेषु अपि भवितुमर्हति, परन्तु यतोहि विशेष्य निघ्नः एषः शब्दः विशेष्यम् आश्रित्य प्रवर्तते इत्यर्थः। निर्जरः युवकः अथवा निर्जरा महिला, निर्जरं मित्रम्, एवं रीत्या तत्र प्रयोक्तुं शक्नुमः। अतः पुल्लिङ्गे तावत् नाम अकारान्तपुल्लिङ्गशब्दप्रसङ्गे तावत् तत्र निर्जर इति शब्दात् प्रथमाविभक्तेः एकवचने यद्रूपं सिद्धं भवति तस्य व्युत्पत्तिः अस्माभिः समासद्वयेन, तत्पुरुषसमासं पुरस्कृत्य बहुव्रीहिसमासं पुरस्कृत्य च दृष्टा। मूले अपि च वयं पश्यन्तः स्मः निर्जरः इति रूपं तत्र पठितं वर्तते। समीचीनम्। इतः अग्रे तत्र द्विवचनं, बहुवचनम् अथवा द्वितीया तृतीया चतुर्थी इत्यादयः याः विभक्तयः वर्तन्ते सप्तम्यन्ताः, तासु विभक्तिषु तत्र कश्चन अस्ति विशेषः। अतः तं विशेषं कथयति, तदेव कथयति निर्जरशब्दस्य विशेषं दर्शयितुम् आह। नाम तत्र विशेषाः वर्तन्ते। सद्यः यत् पुरतः विशेषः उपस्थितः वर्तते तं विशेषं दर्शयितुम् अग्रे आह। नाम अग्रे कथयन्नस्ति। किं कथयन्नस्ति? आह अर्थात् कथयति इति पूर्वमेव भवतां कृते अर्थः तत्र उक्तः अपि वर्तते। अतः आह किम् आह इति चेत् तत्र सूत्रं वर्तते। किं तद्? आम्, जराया जरसन्यतरस्याम् इत्यस्ति। समीचीनं। सूत्रे पदानि कानि कानि कासु कासु च विभक्तिषु वर्तन्ते तद् वयम् आदौ पश्यामः। तत्र जरायाः इति एकं प्रथमं पदं वर्तते। शाकल्यलोपकारणात् विसर्गः न श्रूयमाणः वर्तते, तद् भवन्तः जानन्ति। षष्ठीविभक्तेः एकवचनम् अस्ति। सम्यक्। जरायाः। द्वितीयं पदं भवति जर्स् इति। जर्स् इति विधीयमानं प्रथमान्तं वर्तते। सम्यक्। अन्यतरस्याम् इति तत्र विभक्तिप्रतिरूपकम् अव्ययं भवति। अर्थात् तद् तत्र नाम विभाषा अथवा विकल्पः इति अर्थः तस्य तत्र अस्ति इति अस्माभिः ज्ञातव्यं। ततः तत्र अग्रे कथयति। नाम अत्र किं किम् अनुवर्तते तस्य विषये चर्चा अत्र क्रियमाणा वर्तते। तत्र व्याख्यातारं पश्यन्तु किं कथयति। अष्टन अविभक्तौ इत्यतः विभक्तौ इत्यनुवृत्तम्। इतः अष्टाध्याय्यं पश्यन्तु।
अष्टाध्याय्यां क्वत्यः एषः प्रसङ्गः, सप्तमाध्यायः अस्ति, द्वितीयः पादः अस्ति, तत्रापि 1,100तमम् इदं सूत्रं भवति। समीचीनम्। अतः तत्र तत्रैव तस्मिन्नेव क्रमे अष्टाध्याय्याम् अष्टन आविभक्तौ इति सूत्रं पठ्यते। तस्मात् सूत्रात् अत्र विभक्तौ इत्यस्य पदस्य अनुवर्तनं भवति। समीचीनम्। ततः कथयति अचिरऋतः इत्यतः अनुवृत्तेन अचि इत्यनेन विशेष्यते इति। नाम यत् अष्टन आविभक्तौ इत्यस्मात् विभक्तौ इति खलु अनुवृत्तं, तत् केन सह विशेष्यते, अर्थात् अचिरऋतः इत्यस्मात् अचि इति यद् अनुवर्तते तेन सह विशेष्यते। अर्थात् विभक्तिः अच् इति आभ्याम् इति अनयोः मध्ये विशेष्यविशेषणभावः भवति। विभक्तिः विशेष्यपदं। कीदृशी विभक्तिः? अच् रूपा विभक्तिः। अच् इति नाम अच् इत्यनेन एकः कश्चन स्वरविशेषः गृह्यते। सप्तमी च अत्र श्रूयते अचि। अतः कृत्वा विशेष्यविशेषणभावयोः अनयोः उपस्थितयोः तत्र तदन्तविधिः प्राप्तः भवति। परन्तु तदन्तविधिम् अपि प्रबाध्य तत्र तदादिविधिः अत्र भवति। अतः तद्विषये एव तत्र व्याख्याता अग्रे कथयन्नस्ति यत् इति तदादिविधिः, नाम तदादिविधिः केन? यस्मिन् विधिस्तदादावल्ग्रहणे इति च येन विधिस्तदन्तस्य इति सूत्रपठनवेलायाम् अस्माभिः तत्र विस्तरेण पठितं। नाम तदन्तविधेः अपवादः तत्र उपस्थितः भवति यदि तत्र विशेष्यविशेषणपदयोः सप्तम्यन्तं पदं क्वचित् तत्र दृश्यमानं भवति वान्तो यि प्रत्यये इति सूत्रसन्दर्भे अस्माभिः इदं पठितम् आसीत्। भवन्तः तत् स्मरेयुः। समीचीनं। तर्हि तदाह नाम एतावद् अत्र उक्त्वा अथवा प्रतिपाद्य, नाम अनुवृत्त्यादिकं सर्वं बुद्धौ कृत्वा तदनन्तरं सूत्रार्थम् अत्र कथयन्नस्ति। तर्हि सूत्रे विद्यमानानि पदानि अपि अनुवृत्त्या च लब्धानि यानि पदानि तानि चापि अत्र आश्रित्य अग्रे नाम सूत्रार्थः उच्यते। तत्र व्याख्यात्रा इङ्गितं क्रियमाणम् अस्ति। व्याख्याता कथयन्नस्ति जराशब्दस्य इत्यादिना इति। तत्र मूले इदानीं सूत्रार्थे अस्माभिः अवधानं कर्तव्यम्। अपि च स्मर्तव्यं वयं निर्जर इति अकारान्तं शब्दं तत्र तत्पुरुषसमासद्वारा निर्गतः निष्क्रान्तः जरायाः इति विग्रहे तद्धितसमासे च निर्गता जरा यस्मात् इति विग्रहे च निर्जर इति शब्दं यं वयं साधितवन्तः, तस्य अकारान्तस्य निर्जरशब्दस्य प्रथमाविभक्तेः एकवचनस्य रूपं वयम् एतावता साधितवन्तः स्मः। ततः अग्रे यानि रूपाणि साधनीयानि सन्ति तेषां रूपाणां विषये वयम् अधुना अत्र पठन्तः स्मः इत्यपि तत्र नैव विस्मर्तव्यम्। समीचीनम्। अस्तु, सूत्रस्य अर्थः अवलोकनीयः। तत्र मूले उच्यते, पश्यन्तु, जराशब्दस्य जरस् वा स्यात्, अन्यतरस्याम् इति मूले वर्तते एव खलु। तत्र जरा इति शब्दः यः वर्तते तस्य स्थाने जरस् इति आदेशः भवति। समीचीनं। विकल्पेन भवति, परन्तु कदा भवति इति तत्र कानिचन निमित्तानि वर्तन्ते। यथा तत्र उच्यते अग्रे, पश्यन्तु, अजातौ विभक्तौ, नाम अजादिः विभक्तिः यदा परतः भवति तदा अस्य जरा इत्यस्य शब्दस्य स्थाने जरस् इति आदेशः भवति इति तत्र अस्य अर्थो भवति।
समीचीनं। ततः तर्हि अजादयः विभक्तयः के काः तत् स्मर्तव्यं। प्रथमद्विवचने अजादिविभक्ति अस्ति। औ सु औ जस् औ इति प्रथमाविभक्तेः एकवचनं तु नास्ति। औ जस् जसः अस् अवशिष्यते अतः सोऽपि अजादिः अस्ति। औट् शस् द्वितीयाविभक्ति तु समग्रापि अजादिः। तृतीयायाः एकवचनं टा तस्य आ अवशिष्यते अतः। चतुर्थी विभक्तेः एकवचनं ङे तस्य ए अवशिष्यते अतः अजादिः अस्ति। पञ्चमी विभक्तेः एकवचनं अस् अवशिष्यते अतः अजादिविभक्तिः भवति। षष्ठी विभक्तेः एकवचनं अस्, द्विवचनम् ओस्, बहुवचनम् आम्, सर्वाः अपि अजादयः विभक्तयः। सप्तमी विभक्तेः एकवचने ङि, द्विवचने ओस् इति विभक्तिद्वयम् अजादि वर्तते। बहुवचनस्थः सुप्रत्ययस्तु अथवा सुपविभक्तिस्तु अजादिः नास्ति। अपि च एतेषां प्रत्ययानां विभक्तिश्च इत्यनेन सूत्रेण अस्माभिः विभक्तिसंज्ञा अपि पठिता इत्यपि भवन्तः जानन्ति। एवं तर्हि जराशब्दस्य स्थाने जरसि इति आदेशः यः सः आदेशः तदा एव जराशब्दस्य स्थाने भविष्यति यदा तस्मात् परतः अजादिविभक्तिः काचित् भविष्यति। एकविंशत्यां सुऔजस् इत्यादिषु एकविंशत्यां विभक्तिषु अजादिविभक्तिः एव अत्र परतः अपेक्षिता अस्ति इत्यपि अस्माभिः तत्र नैव विस्मर्तव्यम्। सम्यक्। ततः अग्रे व्याख्यात्रा कश्चन विशेषः उच्यमानः अस्ति। किं कथयति पश्यन्तु। ननु जराशब्दस्य विधीयमानः जरसादेशः कथं निर्जरशब्दस्य भवेत् इति तत्र पृच्छ्यते, आशङ्क्यते, जिज्ञासा स्थाप्यते। सूत्रेण नाम द्विवचने अस्माभिः रूपं किं निर्मातव्यं, निर्जरसौ, बहुवचने निर्जरसः। तच्च निर्जर इति यः अकारान्तः शब्दः आरम्भे अस्माभिः साधितः खलु, तस्मिन् यः जर इति शब्दः वर्तते, यः जराशब्दस्य आकारस्य ह्रस्वकरणानन्तरं लब्धः वर्तते, तस्य स्थाने जर्स् इति आदेशकरणानन्तरं निरजरसौ, निरजरसः इत्यादीनि रूपाणि साधयिष्यन्ते अस्माभिः। परन्तु अत्र किं कथयन्, किम् आक्षेपं कुर्वन् अस्ति पूर्वपक्षी, तद्व्याख्याता कथयति। ननु जराशब्दस्य विधीयमानः जरसादेशः कथं निर्जरशब्दस्य भवेत् वा न वा। सूत्रेण तु जरा इत्यस्य एव स्थाने, अतः जरायाः इति तत्र षष्ठी विभक्तिः वर्तते, जरा इत्यस्य शब्दस्य स्थाने एव तत्र जरसादेशः खलु उच्यमानः वर्तते वा न वा। तर्हि तत्र सूत्रे निर्जर इत्यत्र यः जरा निर्जर नाम सूत्रे निर्जरशब्दस्य जराशब्दः इति तु नोच्यमानः वर्तते, अथवा निर्जर इत्यस्मिन् शब्दे यः जराशब्दः इत्यस्य स्थाने जरसादेशः भवतु इति नो खलु उच्यमानः वर्तते। अस्माकं च सविधे द्वितीया प्रथमाविभक्तेः द्विवचने का स्थितिः अस्ति, निर्जर औ। अस्यां स्थितौ तत्र अस्माकं सविधे जराशब्दस्तु नास्ति, अस्माकं सविधे तु निर्जरशब्दः वर्तते। अतः तत्र जराशब्दस्य स्थाने यः जरसादेशः उच्यमानः वर्तते, सः निर्जरशब्दे यः जराशब्दः तस्य स्थाने कथं वा भवितुमर्हति। यतोहि तत्र तन्नाम तत्र जरा इति शब्दः एव नास्ति, निर्जरशब्दः अस्माकं सविधे अस्ति, तर्हि तत्र उच्यते इत्यतः आह। नाम एतादृशजिज्ञासायां जातायां तत्र कथ्यते, किं कथ्यते इति चेत्, पदेति मूले पश्यन्तु काचित् परिभाषा वर्तते। एषा परिभाषा असकृत् अस्माभिः श्रुता वर्तते। तस्याः परिभाषायाः विषये कथयति किम्। पदाङ्गाधिकारे तस्य च तदन्तस्य च इति। समीचीनम्।
नाम पदाङ्गाधिकारे आदौ परिभाषायाः तत्र पदपरिचयः प्राप्तव्यः। पदाङ्गाधिकारे सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। सम्यक्। ततः तस्य अपि च पदाङ्गाधिकारे इत्यत्रापि अस्माभिः विग्रहः ज्ञातव्यः। पदञ्च अङ्गं च पदङ्गे तयोः अधिकारः पदाङ्गाधिकारः तस्मिन् पदाङ्गाधिकारे इति तत्र विषयः स्पष्टतया ज्ञातव्यः। समीचीनं। तस्मिन् पदाङ्गाधिकारे तर्हि तत्र तस्य इति नाम अग्रिमं पदं यत् परिभाषायाः वर्तते तस्य इति षष्ठीविभक्तेः एकवचनं भवति। समीचीनं। तस्य च इति अव्ययपदं भवति। तदन्तस्य इत्यपि षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। च इति पुनः तत्र अव्ययपदं भवति। समीचीनं। तर्हि इति तु पदच्छेदः। अर्थः कः? परिभाषायाः अर्थः कः? तत्र पश्यन्तु। व्याख्याता कथयन्नस्ति पदाङ्गाधिकारे पदाधिकारे अङ्गाधिकारे च। अष्टमाध्याये पदाधिकारः भवति। सप्तमाध्याये अङ्गाधिकारः भवति। सद्यः अत्र अङ्गाधिकारेण अस्माकं प्रयोजनम् अस्ति। षष्ठाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं भवति अङ्गस्य। ततः सप्तमाध्यायस्य परिसमाप्तिं यावत् अङ्गाधिकारः सः गच्छति। समीचीनं। तर्हि तत्र पदाधिकारे अङ्गाधिकारे च यस्य यद्विहितम् एवं खलु। नाम तस्मिन् अधिकारे यैः सूत्रैः यस्य स्थाने यद्यद् विहितम् अथवा यस्मात् यद्यद् विहितम् आदेशत्वेन एव विहितम् इति न, कथञ्चिद् वा आगमत्वेन वा अथवा कथञ्चिद् वा यद्यद् विहितं तत् तस्य नाम यस्य विहितं तस्य तदन्तस्य च भवति इत्यर्थः। तस्य स्थाने तु भवत्येव, परन्तु तदन्तस्यापि तद् भवत्येव इति तत्र अर्थः उच्यते। समीचीनं। पश्यन्तु, इदं यत् सूत्रम् अस्माकं पुरतः वर्तते किल, किं जरायाः जरसन्न्यतरस्याम्, इदम् अपि सूत्रं तत्र अङ्गाधिकारे पठितं वर्तते। भवन्तः तत्र सावधानं यदि पश्यन्ति, नाम तत्र अङ्गस्य यः अधिकारः मया अधुनैव सूचितः षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रादारभ्य ततः आरभ्य तत्र अग्रे सप्तमाध्यायस्य समाप्तिं यावत् अङ्गाधिकारः भवति। अतः इदं सूत्रं जरायाः जरसन्न्यतरस्याम् इदं सूत्रमपि तस्मिन् एव अधिकारे वर्तते। सम्यक्। तर्हि पश्यन्तु, किं ज्ञातं तर्हि एतेन सूत्रेण जराशब्दस्य जरस् इति आदेशः उक्तः। तर्हि तस्य च तदन्तस्य च, अर्थात् जराशब्दस्य स्थाने अपि जरस आदेशः भवति, अपि च जरान्तस्य शब्दस्य स्थाने अपि जरस् इति आदेशः भवति। सम्यक्। अस्माकं पुरतः तावत् जराशब्दः तु केवलः नास्ति, अस्माकं पुरतस्तु तावत् जरान्तः शब्दः वर्तते इति स्मर्तव्यम्। एवं खलु। जरा अन्ते यस्य, निर्जर इति शब्दे जराशब्दः एव खलु अन्ते वर्तते। तत्रापि अस्माभिः तस्य आकारस्य अकारः विहितः वर्तते। अतः निश्चयेन निर्जर इति शब्दः यः वर्तते तस्य शब्दस्य स्थाने अपि जरस् इति आदेशः भवितुम् अर्हति। अधुना अत्र बह्व्यः जिज्ञासाः भवतां मनस्सु स्युः, यत् जराशब्दस्य
नाम समग्रस्य निर्जरशब्दस्य स्थाने जरस आदेशो वा अथवा निर्जर इत्यस्मिन्नपि यः जरा इति इत्यतः लब्धः जर इति तस्य स्थाने जरसादेशः वा इति आसां सर्वासामपि जिज्ञासानां वयं पुनः स्मरणपूर्वकम् अग्रिमे पाठे पठनं करिष्यामः। अद्य तावत् अस्य पाठस्य एतावानेव विशेषः अत्र उपसंह्रियते। मुनित्रयं नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र 43 पाठः अपि सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः। 43 इति न 44 पाठः सम्पन्नतां गतः।